श्रीविघ्नेशपुराणसारमुदितं व्यासाय धात्रा पुरा, व्यासा पुरा तत्खण्डं प्रथमं महागणपतेश्चोपासनाख्यं यधा संहर्तुं त्रिपुरं शिवेण गणपस्यादौ कृतं पूजनं कर्तं सृष्टिमिमां विधिना व्यासेन बुद्ध्याप्तये सङ्कष्ट्याश्च विनायकस्य च मनोस्तानस्य तीर्थस्य वै दूर्वाणां महिमेति भक्तिचरितं तत्पार्थिवस्यार्चनं तेभ्यो यैर्यदिभीप्सितं गणपतिस्तत्तत्प्रतुष्टो ददौ ताः सर्वान् असमर्थ एव कथितं ब्रह्मा कुतो मानवः क्रीडाकाण्डमधोवदे कृतयुगे श्वेतत्सविः काश्यभः सिंहाङ्कस्सविनाजकोदशभुजो भूत्वादकाशीं यजौ हत्वा तत्र नरान्तकं तदनुजं देवान्तकं दानवं त्रेतायां शिवनन्दनो रसभुजो जातो मजूरध्वजः हत्वा तं कमलासुरं च सगणं सिन्धुं महादैत्यपं पश्चात्सिद्धिमतीसुते कमलजस्तस्मै च ज्ञानं ददौ द्वापारे तु गजाननो युगभुजगौरीसुतः सिन्दुरम् सम्मर्द्य स्वकरेण तं निजमुखे च खुद्वजो लिप्तवान् गीताया उपदेशये वीकृतो राज्ञे वरेण्याय वै तुष्टा याध च धूम्रकेतरभिदो विप्रसधर्मर्धिकः अश्वाङ्को द्विभुजोऽसितो गणपतिर्मिलेच्छान्तकस्वर्णदः क्रीडाकाण्डमिदं गणस्य हरिडा प्रोक्तं विधात्रे पुरा एतत् श्लोकसु पञ्चकं प्रतिदिनं भक्त्या पटेद्यः पुमान् निर्वाणं परमं व्रजेत् सकलान् भुक्त्या सुभोगानपि इति पञ्चश्लोकी गणेशपुराणं परदेवतार्पणमस्तु